नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः पञ्चविंशतितमः श्लोकः अहमत्र पठामि। अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अतः श्लोकस्य अस्य पदच्छेदः अव्यक्तः अयम् अचिन्त्यः अयम् अविकार्यः अयम् उच्यते तस्माद् एवं विदित्वा येनं न अनुशोचितुम् अर्हसि। अनन्तरं श्लोकस्य अस्य अन्वयः अयम् अव्यक्तः अचिन्त्यः अविकार्यः उच्यते येनम् एवं विदित्वा अनुशोचितुं न अर्हसि। अतः श्लोकस्य सारांशः शृण्वन्तु भवन्तः। अयम् आत्मा चक्षुरादि इन्द्रियाणाम् अगोचरः भवति। मनसः बुद्धेश्च अविषयः इत्यतः अचिन्त्यः परिणामे अधीनः भवति इत्यतः अविकारी च भवति इत्युच्यते। इत्थम् आत्मसम्बन्धीनि कार्याणि विचिन्त्य त्वं शोचितुं न अर्हसि इति कृष्णः अर्जुनं प्रति उपदेशरूपेण ब्रवीति। धन्यवादः।